श्रीलक्ष्मी कल्याणी कमला कमलालया पद्मा मामकचेतसद्मिनी हृत्पद्मे वसतु विष्णुना साकम्। तत्सदो श्रीमतिपदैः चतुर्भिश्चतुरागमैः चतुर्मुखस्तुता मह्यमिन्दिरेष्टं प्रयच्छतु। सच्चित्सुखत्रयी मूर्ति स्वर्णपुण्यफलात्मिका सर्वेश महिषी मह्यमिन्दिरेष्टं प्रयच्छतु। विद्या वेदान्त सिद्धान्त विचयन विचारजा विष्णुस्वरूपिणी मह्यमिन्दिरेष्टं प्रयच्छतु। विद्या वेदान्त सिद्धान्त विवेचन विचारजा विष्णुस्वरूपिणी मह्यमिन्दिरेष्टं प्रयच्छतु। तुरीयाद्वैत विज्ञान सिद्धिसत्त्वा स्वरूपिणी सर्वतत्त्वमयी मह्यमिन्दिरेष्टं प्रयच्छतु। वरदा भयदाम्भोजधरपाणि चतुष्टया वागीश जननी मह्यमिन्दिरेष्टं प्रयच्छतु। रेचकैः पूरकैः पूर्णकुम्भकैः पूतदेहिभिः मुनिभिर्भावितमह्यमिन्दिरेष्टं प्रयच्छतु। नित्यक्षरमुपासन्तो यत्प्रसादेन सन्ततिं कुलस्य प्राप्नुयुर्मह्यमिन्दिरेष्टं प्रयच्छतु। यन्त्रमन्त्रक्रियासिद्धिरूपा सर्वसुखात्मिका यजनादिमयी मह्यमिन्दिरेष्टं प्रयच्छतु। भगवच्चक्षुते विष्णुवनन्ते नित्यवासिनी भगवत्यमला मह्यमिन्दिरेष्टं प्रयच्छतु। गोविप्रवेद सूर्याग्निगङ्गा बिल्वसुवर्णगा सालग्राममयी मह्यमिन्दिरेष्टं प्रयच्छतु। देवता देवतानां च क्षीरसागरसम्भवा कल्याणी भार्गवी मह्यमिन्दिरेष्टं प्रयच्छतु। भक्तियो वचसा नित्यं सत्यमेव न चानृतं तस्मिन् या रमते मह्यमिन्दिरेष्टं प्रयच्छतु। स्यमन्तकादिमणयो यत्प्रसादांशकांशकाः अनन्तविभवा नित्यमिन्दिरेष्टं प्रयच्छतु। धीराणां व्यासवाल्मीकिपूर्वाणां वाचकं तपः यत्प्राप्तिफलकं मह्यमिन्दिरेष्टं प्रयच्छतु। महानुभावैर्मुनिभिः महाभागैस्वपस्विभिः आराध्य प्रार्थिता मह्यमिन्दिरेष्टं प्रयच्छतु। हिमाचलसुता वाणी सख्यसौभाग्यलक्षणा या मूलप्रकृतिर्महिमिन्दरेष्टं प्रयच्छतु। धिया भक्त्या भिया वाचा तपःशौचक्रियार्जवैः सद्भिः समर्चिता मह्यमिन्दिरेष्टं प्रयच्छतु। योगेन कर्माणा भक्त्या श्रद्धाय श्रीसमाप्यत् सत्यशौचपरैर्मह्यमिन्दिरेष्टं प्रयच्छतु। योगक्षेमौ सुखादीनां पुण्यजानां निजार्थिने ददाति दयया मह्यमिन्दिरेष्टं प्रयच्छतु। न शरीराणि चेतांसि करणानि सुखानि च यदधीनानि सा मह्यमिन्दिरेष्टं प्रयच्छतु। प्रज्ञामयुर्बलं वित्तं प्रजामारोग्यमीशतां यशः पुण्यं सुखिं मह्यमिन्दिरेष्टं प्रयच्छतु। चोरारिव्यालरोगर्न ग्रहपीडा निवारिणी अनीतीरभयं मह्यमिन्दिरेष्टं प्रयच्छतु। दयामाश्रितवात्सल्यं दाक्षिण्यं सत्यशीलतां नित्यं या वहते मह्यमिन्दिरेष्टं प्रयच्छतु। या देव व्याजकरुणा या जगज्जननी रमा स्वतन्त्रशक्तिर्या मह्यमिन्दिरेष्टं प्रयच्छतु। या देव्य व्याजकरुणा या जगज्जननी रमा स्वतन्त्रशक्तिर्या मह्यमिन्दिरेष्टं प्रयच्छतु। ब्रह्मण्य सुब्रह्मण्योक्तां गायत्रक्षरसंहिताम् इष्टासिद्धिर्भवे नित्यं पठतामिन्दिरास्तुतिम्। ब्रह्मण्य सुब्रह्मण्योक्तां गायत्रक्षरसंहिताम् इष्टसिद्धिर्भवे नित्यं पठतामिन्दिरास्तुतिम्। श्रीलक्ष्मी कल्याणी कमला कमलालया पद्मा मामकचेतसद्मिनी हृत्पद्मे वसतु विष्णुना साकम्। तत्सदो श्रीमतिपदैः चतुर्भिश्चतुरागमैः चतुर्मुखस्तुता मह्यमिन्दिरेष्टं प्रयच्छतु। सच्चित्सुखत्रयी मूर्ति स्वर्णपुण्यफलात्मिका सर्वेश महिषी मह्यमिन्दिरेष्टं प्रयच्छतु। विद्या वेदान्त सिद्धान्त विचयन विचारजा विष्णुस्वरूपिणी मह्यमिन्दिरेष्टं प्रयच्छतु। विद्या वेदान्त सिद्धान्त विवेचन विचारजा विष्णुस्वरूपिणी मह्यमिन्दिरेष्टं प्रयच्छतु। तुरीयाद्वैत विज्ञान सिद्धिसत्त्वा स्वरूपिणी सर्वतत्त्वमयी मह्यमिन्दिरेष्टं प्रयच्छतु। वरदा भयदाम्भोजधरपाणि चतुष्टया वागीश जननी मह्यमिन्दिरेष्टं प्रयच्छतु। रेचकैः पूरकैः पूर्णकुम्भकैः पूतदेहिभिः मुनिभिर्भावितमह्यमिन्दिरेष्टं प्रयच्छतु। नित्यक्षरमुपासन्तो यत्प्रसादेन सन्ततिं कुलस्य प्राप्नुयुर्मह्यमिन्दिरेष्टं प्रयच्छतु। यन्त्रमन्त्रक्रियासिद्धिरूपा सर्वसुखात्मिका यजनादिमयी मह्यमिन्दिरेष्टं प्रयच्छतु। भगवच्चक्षुते विष्णुवनन्ते नित्यवासिनी भगवत्यमला मह्यमिन्दिरेष्टं प्रयच्छतु। गोविप्रवेद सूर्याग्निगङ्गा बिल्वसुवर्णगा सालग्राममयी मह्यमिन्दिरेष्टं प्रयच्छतु। देवता देवतानां च क्षीरसागरसम्भवा कल्याणी भार्गवी मह्यमिन्दिरेष्टं प्रयच्छतु। भक्तियो वचसा नित्यं सत्यमेव न चानृतं तस्मिन् या रमते मह्यमिन्दिरेष्टं प्रयच्छतु। स्यमन्तकादिमणयो यत्प्रसादांशकांशकाः अनन्तविभवा नित्यमिन्दिरेष्टं प्रयच्छतु। धीराणां व्यासवाल्मीकिपूर्वाणां वाचकं तपः यत्प्राप्तिफलकं मह्यमिन्दिरेष्टं प्रयच्छतु। महानुभावैर्मुनिभिः महाभागैस्वपस्विभिः आराध्य प्रार्थिता मह्यमिन्दिरेष्टं प्रयच्छतु। हिमाचलसुता वाणी सख्यसौभाग्यलक्षणा या मूलप्रकृतिर्महिमिन्दरेष्टं प्रयच्छतु। धिया भक्त्या भिया वाचा तपःशौचक्रियार्जवैः सद्भिः समर्चिता मह्यमिन्दिरेष्टं प्रयच्छतु। योगेन कर्माणा भक्त्या श्रद्धाय श्रीसमाप्यत् सत्यशौचपरैर्मह्यमिन्दिरेष्टं प्रयच्छतु। योगक्षेमौ सुखादीनां पुण्यजानां निजार्थिने ददाति दयया मह्यमिन्दिरेष्टं प्रयच्छतु। न शरीराणि चेतांसि करणानि सुखानि च यदधीनानि सा मह्यमिन्दिरेष्टं प्रयच्छतु। प्रज्ञामयुर्बलं वित्तं प्रजामारोग्यमीशतां यशः पुण्यं सुखिं मह्यमिन्दिरेष्टं प्रयच्छतु। चोरारिव्यालरोगर्ण ग्रहपीडा निवारिणी अनीतीरभयं मह्यमिन्दिरेष्टं प्रयच्छतु। दयामाश्रितवात्सल्यं दाक्षिण्यं सत्यशीलतां नित्यं या वहते मह्यमिन्दिरेष्टं प्रयच्छतु। या देव व्याजकरुणा या जगज्जननी रमा स्वतन्त्रशक्तिर्या मह्यमिन्दिरेष्टं प्रयच्छतु। या देव्य व्याजकरुणा या जगज्जननी रमा स्वतन्त्रशक्तिर्या मह्यमिन्दिरेष्टं प्रयच्छतु। ब्रह्मण्य सुब्रह्मण्योक्तां गायत्रक्षरसंहिताम् इष्टासिद्धिर्भवेन्नित्यं पठतामिन्दिरास्तुतिम्। ब्रह्मण्य सुब्रह्मण्योक्तां गायत्रक्षरसंहिताम् इष्टसिद्धिर्भवेन्नित्यं पठतामिन्दिरास्तुतिम्।